सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अहो गतिः कष्टदेयम्। डाक्टर् गोपालनारायण शर्मा। पूर्वं 4 भ्रातरः आसन्। तैः कदापि विद्याभ्यासः न कृतः। तेषां पिता कथाकारवृत्तिं करोति स्म। पिता यदा दिवङ्गतः तदा एते अनाश्रयाः जाताः। ते अचिन्तयन् नगरं गत्वा वयमपि कथाकारवृत्तिं करवाम इति। ते राजास्थानं गत्वा राजानम् अवदन्, वयं कथाकाराः, कथाश्रवणाय व्यवस्था कर्तव्या इति। वस्तुतः राजा अपि मूर्खः एव, किन्तु राज्ञी बुद्धिमती, विद्यावती, सुशीला च। अतः सा तान् उद्दिश्य अस्तु इति उक्तवती। अनन्तरदिने कथाश्रवणाय व्यवस्था कृता। 4 अपि भ्रातरः मञ्चं प्रति आगतवन्तः। आदौ ज्येष्ठस्य पर्यायः, किन्तु जनानां राज्ञः राज्ञ्याः च दर्शनात् तस्य धैर्यं च्युतं जातम्। शुष्ककण्ठः कम्पमानपादः च सः ज्ञातां कथामपि विस्मृतवान् एव। तस्य मुखात् एकमेव वचनं निर्गतम्, अहो गतिः कष्टदा इयम् इति। ततः सः मौनेन उपाविशत्। तदा वस्तुस्थितिं ज्ञातवती राज्ञी अवदत्, मान्येन कथाकारेण रामस्य कथा अतिसंक्षेपेण विवृता। रामः स लक्ष्मणः स सीतः च अरण्यं गतः अस्ति। भरतशत्रुघ्नौ मातामहस्य गृहे स्तः। दशरथश्च दिवङ्गतः। तदा मन्त्री सुमन्त्रः एतत् वाक्यं वदति इति। ततः द्वितीयेन कथा अनुवर्तनीया आसीत्, किन्तु तस्यापि स्थितिः अग्रजस्य इव एव। सः अपि एकमेव वाक्यम् उक्त्वा तूष्णीम् अतिष्ठत्। तस्य वाक्यम् आसीत्, यत्तवासीत् ममापि सा इति। एतस्यापि विवरणरूपेण राज्ञी उक्तवती। एतेन मान्येन किष्किन्धाकाण्डस्य सारः उक्तः। तव भार्यां रावणः यथा अपहृतवान् तथा मम भार्याम् अग्रजः वाली वशीकृतवान् अस्ति इति अस्य वाक्यस्य तात्पर्यम् इति। तृतीयस्य स्थितिः अपि अग्रजयोः इव एव आसीत्। सोऽपि कष्टेन कियत्कालं चलेत् एषा इति उक्त्वा मौनम् आश्रितवान्। तदा राज्ञी विवृतवती, एतेन मान्येन लङ्काकथा विवृता अस्ति। मेघनाद कुम्भकर्णादीनां मरणवार्तां श्रुत्वा मण्डोदरी रावणं यत् पृच्छति सा कथा अत्र निहिता अस्ति इति। चतुर्थः अपि भ्रातॄणामेव दशां प्राप्य यच्छक्यं तत् कृतं मया इति उक्त्वा मौनम् आश्रितवान्। तदा राज्ञी पुनः विवृतवती, सेनापतीनां मरणवार्तां श्रुत्वा लङ्काधिपतिः असहायकतया एतत् वचनम् अवदत्। सा एव कथा एतेन निरूपिता इति। सन्तुष्टः राजा चतुर्भ्यः अपि पारितोषिकं दत्तवान्। कार्यक्रमसमाप्तेः अनन्तरं राज्ञी तान् भ्रातॄन् आहूय, इतः ग्रामं गत्वा स्वशक्त्यनुगुणं किमपि कृत्वा जीवन्तु भवन्तः। कथाकथनादिषु प्रवृत्तिः सर्वथा मास्तु। शुभं भवतु भवताम् इति। 4 अपि लज्जया शिरः अवनमय्य राज्ञीं नमस्कृत्य ततः ग्रामं प्रति गतवन्तः।